नमो नमः। जय श्री राम, जय गौ माता, जय गोपाल, जय सनातन। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। श्री कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय श्री गोविंदाय नमो नमः। सर्वेभ्यः मम नमस्कारः। अहं यशवंत शास्त्री अद्य अस्माकं संघशताब्दी वर्षनिमित्तं भवद्भिः सह किञ्चित् संस्कृत सम्भाषणं कर्तुम् इच्छामि। वयं सर्वे जानीमः अस्माकं भारतदेशे राष्ट्रीय स्वयं सेवक संघस्य 100 वर्षाणि समाप्तानि जातानि। तदनिमित्तम् अस्माकं राष्ट्रभक्तानां द्वारा समग्र भारतदेशे संघशताब्दी वर्षनिमित्तं भिन्न भिन्न प्रकारेण धार्मिक उत्सवं तथा च शैक्षणिक आयोजनं क्रियते। तदनुसारं वयमपि अस्माकं डिसानगरं प्रति सत्यनारायणस्य कथा कीर्तनम् आयोजनं कृतमस्ति तथा च संस्कृत सम्भाषण शिबिराणाम् आयोजनं कृतम् अस्ति। भवन्तः सर्वे अपि कुर्वन्तु इति मम प्रार्थना अस्ति। सनातन धर्मस्य कृते तथा च अस्माकं समाजस्य कृते राष्ट्रस्य कृते अस्माभिः किमपि कार्यम् अस्मिन् वर्षे करणीयम् इति मम प्रार्थना अस्ति। सनातन धर्मस्य रक्षणं कर्तुम् अधिकाधिकं श्रीमद्भगवद्गीतायाः पठनं पाठनं बहु आवश्यकम् अस्ति। वयं सर्वे गीतायाः पुस्तकं गृहे मन्दिरं प्रतिस्थापयामः, तस्य पूजामपि कुर्मः, किन्तु तस्य विषये किमपि ज्ञानं वा पठनं न कुर्मः। अतः अस्माकम् एतद् वर्षं श्रीमद्भगवद्गीतायाः पठनं पाठनं कृते अपि वयं कुर्मः। ये केऽपि अस्माकं समाजस्य जनाः श्रीमद्भगवद्गीतां संस्कृतेन पठितुम् इच्छन्ति ते अवश्यमेव मम सम्पर्कं कुर्वन्तु। अहं सर्वेभ्यः श्रीमद्भगवद्गीतायाः कर्मयोगं, ज्ञानयोगं, भक्तियोगं, मुक्तियोगम् इति 18 अध्याय अहं पाठयिष्यामि तथा च संस्कृतभाषायां पाठयिष्यामि। तेन कारणेन भवतः आध्यात्मिकज्ञानम् अपि भविष्यति। अस्माकं सर्वेभ्यः जनेभ्यः वयं सर्वे सूचनां दद्मः। एतद् वर्षम् अस्माकं राष्ट्रीय स्वयंसेवक संघस्य संघशताब्दी निमित्तं वयं सर्वे एकत्रीभूत्वा कुर्मः। नमो नमः। जय तु संस्कृतं, जय तु भारतम्।